પાટીલવાડી માવડી મારી દુખિયાની દાતાર પાટીલવાડી માવડી મારી દુખિયાની દાતાર કુળદેવી મારી ખોડલ માડી દુખિયાની દાતાર રાજપરાવાળી ભેડી રે જય સમરે કર સહાય કુળદેવી મારી ખોડલ માડી હો પાટીલવાડી માવડી મારી દુખિયાની દાતાર કુળદેવી મારી ખોડલ માડી દુખિયાની દાતાર રાજપરાવાળી રાજી રે જે સમરે કર સહાય પાટીલવાડી માવડી મારી હો કુળદેવી મારી ખોડલ માડી હો રખિયાની બેનળી તે તો ત્રિશુળ લીધું હાથે હે પાતાળ લોકથી પ્રગટ્યા માડી મામડિયાને દ્વારે દેવલબાઈની દીકરી ખોડલ આવજે મારી વારે ભાવનગરમાં બેઠી માડી ભેડિયાવાળી આય ભાવનગર માં બેઠી માડી શશી ગુરુ દર્શન ક્ષણ મારે તાપને દૈન્ય હો સુધરે તેના બંને લોક સુધરે તેના બંને લોક સુધરે તેના બંને લોક સુધરે તેના બંને લોક રહે ન તેને ક્યાંય શોક અધમો ધારણ તારું નામ અધમો ધારણ તારું નામ અધમ ઉધારણ તારું નામ અધમ ઉધારણ તારું નામ ગાતા સરે ન શાશકા सुमरो दत्त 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 मना दत्त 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 सुमरो दत्त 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 मना दत्त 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 श्री अनसूयानंदन दत्त श्री अनसूयानंदन जन्मे छिद्रं चक्षुः हृदयस्य मनसो वाति तृण्णं बृहस्पतिर्मे
तद्दधातु तन्नो भवतु भुवनस्य दस्पदेः भूर्भुवः स्वः राजिदायुजे भासो अभिगुणः सखीनामविता चरित्रेणाम् शतं भवास्या वरुणाराधव्या शन्न इन्द्रपूखणपाजसातौषमिन्द्र सोम सुविताय संजोः तन्नो देवीरभिष्टय आपो भवन्तु पीतये संजोरभिस्रवन्तु नः यो न पृथिवीरो भवानक्षरानिवेशने गच्छानः शर्म सप्रथाः आपो हिष्ठामयो भुवस्तान ऊर्ध्वे दधातन हमागोते सन्दसि जिव्यासंयोक्ते सन्दसि जिव्यासम्मा नमस्ते हरसे शोचिखे नमस्ते अस्त्वर्चिखे अन्यास्ते अस्मत्तबन्धो हेदयः पावको अस्मभ्यग्ो शिवो भूर्भुवः स्वः उत्तरिकाशी विश्वेश्वराय नमः नमस्करोमि पश्चिम दिशा वंदन करो ओम अस्मे रुद्रा मेघना प्रभादासो रुद्रहत्यै वरभूतौ सुखदवाशाविदो मम भूर्भुवः स्वभ्यौरिव भूम्ना पृथिवी वह्वरेम्णा तस्यास्ते पृथिवी देवाय जनिष्ठे निमन्नादमन्नाध्याय दधे आयङ्गौः वृष्णिरक्रमेदसदन्मातरं पुरः पितरं च प्रयन् स्वाहा अन्तश्चरति रोचनास्य प्राणादपानति यज्ञन्महिको देवम् त्रिघोषद्धामभिराजति भाक्पतङ्गाय धीयते प्रतिवस्तोरहद्युभे अग्निर्ज्योतिर्ज्योतिरग्निः ताग्घोषे जिन्वते उभावामिन्द्राग्नि आहुपद्या उपाराधसः सहमादयद्यै उभादातारा विघाघोरयीणामुभाभ्वाजस्य सातये भुवे वामयन्ते यो निर्वृत्वियो जातो जातो अरोचराः तञ्जानन्नग्न आरोहाथानो वर्धया मेरुरुचुर्वने घोचितरां विभुभां भीषे भीषे अस्य रत्नामनुद्योतघोषुकरन्दो दूरे अरयः पायाः सहस्रसा मृगीम् तनु वा अग्ने सीतन्वं मे पश्चायुर्दा अग्ने स्यायुर्न्यनत्वा शतको हिमाद्युमन्धर्घो समिदेवागे पयस्वन्तो पयस्कृतघो सहस्वन्दाः सहस्कृतं मसो स्वस्ति ते पारमषीय सन्ध्वमग्ने सूर्यस्य पर्यषादो भावस्तधिया भयम् नमो भरन्त एमसि राजन्तपद्वराणां
यमुना किनारे वालों चढ़ावे यमुना किनारे वालों यमुना किनारे वालों धेनु चरावे यमुना किनारे वालों धेनु चरावे तुम्हारा चितड़ानो चोर वाला ये तुम्हारा चितड़ानो चोर लो मन गंगा यमुना गंगे हर गंगे। वंदन करो माता जी ने। अथ परम वस्त्रं गृहीत्वा ओम भूर्भुवस्व लाल नाड़ा छड़ी लेवानी अरे माताजीने वस्त्र स्वरूपे गणपति बापा ने बधाने પહેરાવો। સ્નાન ચાલે છે ભાઈ હજુ તમારે? હા કરો કરો। गावो हजनधीरेत समात्त समाज्जाता अजावयाः भूर्भुवस्व गणेशादि देवेभ्यो नमः। रक्तसूत्रं श्वेतसूत्रं समर्पयामि। अथ परम भगवान ने भाइयों चंदनનો તિલક કરવાનો, બહેનોએ કંકુનો તિલક કરવાનો, ચોખા ચડાવી પછી પુષ્પ અર્પણ કરો। ઓમ તંજન્યમ બરહિ પ્રવક્ષણ બુરુખં જાતમકરતઃ तेन देवा બે દાણા ચોખાના અર્પણ કરો ભગવાનને। બ્રેહાયશ્ચ મે जवाश्च मे माथाश्च मे नीलाश्च मे मुद्गाश्च मे किमद्यासे किं बाहु किमो ગણેશને અર્પણ કરો। તુલસી પત્ર માતાજીને અર્પણ કરો। ઓમ કાંડાત કાંડાત प्ररोहन्ति परुखः परुखस्पदे एवानो दुर्भे प्रदनु सहस्रेण शतेन च ઓમ વિષ્ણોઃ કર્માણि पश्यत शतो प्रदाने पुष्पसे इन्द्रयज्ञः सहा ઓમ પૂર્વસ્વ ગણેશાદિદેવેભ્યો નમઃ। અર્ધાભરણાની સમર્પયામિ। અબીલ ગુલાલ સિંદૂર હળદર ભગવાનને અર્પણ કરો। दयन्ति जग्गाः कृतस्य दाना अरुको न पाजी काष्ठा बिन्दन्दोर्मिभिः पिन्वमानः भूर्भुवः स्व गणेशादिदेवेभ्यो नमः। परिमल सौभाग्य द्रव्याणि समर्पयामि। नमस्करोमि। ओम समानाय स्वाहा। 4 વાર પાણી મૂકી આપવાનું। ઓમ ભૂર્ભુવઃ સ્વાહા। મધ્યે પાનીયં સમર્પયામિ। उत्तरापोषणं समर्पयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्वर्धनार्थे नमस्कारान् समर्पयामि। नमस्करोमि। भगवान ने चंदन वालू पुष्प अर्पण કરી આપો। એટલે હંમેશા જીવનમાં એવું કામ કરીએ કે આપણે કોઈકને યાદ રહીએ। નાથની કરીએ જય ગણપતિ દેવ દેવા આરતી શ્રી ગણનાથની કરીએ જય ગણપતિ દેવ દેવા ભાવ ધરીને વંદન કરીએ જય ગણપતિ દેવ દેવ દેવા બોલા શંકર દાત જય દેના બોલા શંકર દાત જય દેના સતી પાર્વતી માતા દેના સતી પાર્વતી માતા દેના કાર્તિક સ્વામી રાધા દેના જય ગણપતિ દેવ દેવા આરતી કરીએ પાવન કરીએ જય ગણપતિ દેવ દેવા આરતી શ્રી ગણનાથની કરીએ જય ગણપતિ દેવ
सर्वमङ्गले शिवे सर्वार्थसारिणे शरण्ये त्र्यम्बके गौरी नारायणी नमोस्तुते आरती गणनाथनि करिये जय गंगणपति देव देवा गणपति प्राणनाथ की जय महाकाली मात की जय माके दुख मां संभाल दे सुख मांगे दुख मां संभाल दे माता जी मारी नावने तू कर दे माता दी मारी नावणे तुम बसी हो कण कण अंदर माँ, तुम बसी हो कण कण अंदर माँ, हम ढूंढते रह गए मंदिर में। बसी हो कण कण अंदर माँ, हम ढूंढते रह गए मंदिर में। हम मूढ़मती हम अनजाने, हम मूढ़मती हम अनजाने, माँ सार तुम्हारा क्या जाने। बसी हो कण कण अंदर माँ, हम ढूंढते रह गए मंदिर में। तुम बसी हो कण कण अंदर माँ, हम ढूंढते रह गए मंदिर में। तेरी माया को ना जान सके, तुझको न कभी पहचान सके। हम मोह की निद्रा सोए रहे, माँ इधर उधर ही खोए रहे। तू सूरज तू ही चंद्रमा, तू सूरज तू ही चंद्रमा, हम ढूंढते रह गए मंदिर में। बसी हो कण कण अंदर माँ, हम ढूंढते रह गए मंदिर में। तुम बसी हो कण कण अंदर माँ, हम ढूंढते रह गए मंदिर में। हर जगह तुम्हारे डेरे माँ, कोई खेल न जाने तेरे माँ। इन नैनों को ना पता लगे, किस रूप में तेरी ज्योत जगे। तू पर्वत तू ही समंदर माँ, तू पर्वत तू ही समंदर माँ, हम ढूंढते रह गए मंदिर में। बसी हो कण कण अंदर माँ, हम ढूंढते रह गए मंदिर में। तुम बसी हो कण कण अंदर माँ, हम ढूंढते रह गए मंदिर में। कोई कहता तुम ही पवन में हो, और तुम ही ज्वाला अगन में हो। कहते हैं अंबर और जमीन तुम सब। चामुंडाय च अस्त्राय फट् ऐं नमः शिखायां ह्रीं नमः दक्षिणेत्रे
नेत्रे क्लीं नमः वामनेत्रे जां नमः दक्षिणकर्णे ॐ नमः वामकर्णे दां नमः दक्षिणासापुटे एकं चक्रगदेषु चापपरिकाञ्चोलम्बुचण्डीं शिरः शङ्खं चन्द्रदिं करस्ति नयनां सर्वाङ्गभूषावृताम् नीलाश्मद्युतिमासि पाददशकां सेवे महाकालिकां यामस्तौ त्वपिते हरौ कमलजो हन्तुं मधुं खेटवम् अक्षशरः परशुं गदेषु कुलिशां पद्मं धनुष्कुण्डिकां दन्तं शक्तिमसिञ्च चर्मजलजं गन्धां शुराभाजनम् शूलं पाशुसुदर्शने च ददतीं हस्ते प्रसन्नाननां सेवे सैरिभमर्दिनीमिह महालक्ष्मीं सरोजस्थिताम् शूलहलानि शङ्खमुसले चक्रं धनुः सायकं हस्ताब्जे ददतीं गणान्तविलसच्छीतौषतुल्यप्रभां गौरी देहसमुद्भवां त्रिजगतामाधारभूतां महापूर्वामत्र सरस्वतीमनुभजे शुम्भादिते इत्यार्दिनी ऐं ह्रीं अक्षमालिकायै नमः ॐ माम्माले महामाये सर्वशक्तिस्वरूपिणी चतुर्वर्गस्त्वय्यस्त तस्मान् मे सिद्धिदा भव विघ्नं कुरु माले त्वं गृह्णामि दक्षिणे करे च पकारे च सिद्ध्यर्थं प्रसीद मम सिद्धये ॐ अक्षमालाधिपतये सुसिद्धिं देहि देहि सर्वमन्त्रार्थ साधिनि साधय साधय सर्वसिद्धिं परिकल्पय परिकल्पय मे स्वाहा चामुण्डायै विच्चे स्वाहा ऐं ह्रीं क्लीं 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 चामुण्डायै विच्चे स्वाहा चामुण्डायै विच्चे स्वाहा ऐं ह्रीं क्लीं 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 चामुण्डायै विच्चे क्लीं चामुण्डायै विच्चे स्वाहा ऐं ह्रीं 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 पाहि नो देवी पाहि खड्गेन चाम्बिके गण्डास्वनेन न पाहि चापज्यानि स्वनेन च शिरसे ॐ स्वाहा राज्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी शिखायै वषट् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि ते रक्षास्मां सुता भुवं कवचाय ॐ खड्गशूलगदादीनि यानि चास्त्रायदम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः नेत्रत्रयाय वौषट् ॐ सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयभ्यस्त्राहि नो देवी दुर्गे देवी नमोस्तुते अस्त्राय फट् ॐ विद्योद्दामसमप्रभां मृगपते स्कन्दस्थितां भीषणां कन्याभिः करवालकेटविलसद्दस्ताभिरासेविताम् हस्तैश्चक्रगदासिकेटविशिखांश्चापं गुणं दर्जनीं बिभ्राणामनलात्मिकारे पुत्रे राधाय मे धनं स्वाहा ॐ वनमभ्यागतो दुःखे निरश्चाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां स्वाहा ॐ प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किं नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतं स्वाहा स्वाहा ॐ किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सत्यं च पितृस्नेहं धनलुब्धिर्निराकृतः स्वाहा ॐ प्रतिस्वदनहादं च हादितेष्व मे मनः किमे तन्नापि जानामि जानन्नपि महामते स्वाहा ॐ यत्प्रेम प्रवणं चित्तं विगुणेष्वै बन्धुषु तेषां कृते निःश्वासो दुर्मनस्यं च जायते स्वाहा ॐ करोमि किं यन्नमनस्तेषु प्रेतेषु निष्ठुरं स्वाहा ॐ मार्कण्डेय उवाच स्वाहा ॐ ततस्तौ सहितो विप्रदं मुनिसमुपस्थितौ स्वाहा समाधिर्नाम वैश्यौसौ स च पार्थिवसत्तमः कृत्वा तूतौ यथा न्यायं यथार्हं तेन सोमं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां स्वाहा मनुष्याणां च यत्तेषां तुल्यमन्न तथोपयोः ज्ञाने विशति पश्येतान् पतङ्गा च उचञ्चुषो स्वाहा ॐ कर्णमोक्षादृतान् मोहात् पीड्यमानानपेक्षुता मानुषामनुजा व्याघ्रसापि गौरव विख्यातो मधुकैतपौ स्वाहा विष्णुकर्णमरुद्भूतौ हन्तुं ब्रह्माण्डमुद्यतौ स नाभिकमले विष्णुस्थितो ब्रह्मा प्रजा
प्रजापतिः स्वाहा स्वागावचरौचक्रो प्रसन्नं च जनार्दनं दुष्टावयोगनिद्रां तामेकाग्रदयश्चितः स्वाहा विबोधनार्थाय हरे हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं शिशुसंहारकारिणीं स्वाहा निद्रां भगवतीं विष्णुरथवां तेजसप्रभो स्वाहा त्वयि तत्पाल्य जय देवी तमसञ्चय सर्वदा विश्वस्तासस्तिरोपालपालने स्वाहा तथा समृद्धि रूपान्ते जगतोच्य जगन्मये महाविद्या महामाया महामेधा महास्तुतिः स्वाहा महामोहाय भवते महादेवी महासूर्यप्रकृतिस्तदशर्वस्य गुणत्रय विभाविनी स्वाहा ॐ कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणात्मं श्री स्वमीश्वरी त्वं ह्रीं त्वं बुद्धिर्भूतम् परमेश्वर्यं च किञ्चित् सदत्वाग्यात्मिके स्वाहा तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयते तदा यया क्रिया जगत्स्रष्टा जगत्पाच्यत्तियो जगत् स्वाहा सात्वमित्थं प्रभावैस्मै उदारैर्देवी संस्तुता स्वाहा मोहयेतौ दुरादर्शा वसुरौ मधुकेतवौ प्रबोधं च जगत्स्वामी नियतामञ्जुलो स्वाहा मोदश्च क्रियतामस्य हन्तुमेतौ महासुरौ स्वाहा ॐ ऋषिरुवाच स्वाहा ॐ एवं वीर्यपराक्रमौ स्वाहा क्रोधरक्तेक्षणावत्तं ब्रह्मानन्दरितोद्यमो समुत्थाय स्थाप्यां यो दे भगवान् जयकारा शेरों वाली का दुर्गा है मेरी माँ अम्बे है मेरी माँ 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 बोलो जय माता की जय हो बोलो जय माता की जय हो जो भी दर पे आए वो खाली ना जाए सबके काम है करती सबके दुख ये हरती मैया शेरों वाली भर दो झोली खाली मैया शेरों वाली भर दो झोली खाली दुर्गा है मेरी माँ अम्बे है मेरी माँ दुर्गा है मेरी माँ मेरी माँ शेरों वाली पूरे करे अरमान जो सारे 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 देती है वरदान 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 जो सारे दुर्गा है मेरी माँ अम्बे है मेरी माँ दुर्गा है मेरी माँ अम्बे लाटा वाली सारे जग को खेल खिलाए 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 बिछड़ों को जो खूब मिलाए बिछड़ों को जो खूब मिलाए बिछड़ों को जो खूब मिलाए सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु चेतनित्यभिधीयते नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ॐ या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा छायारूपेण संस्थिता नमस्तस्यै नमो नमः
नमः स्वाहा ओम या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा ओम या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै नमो नमः स्वाहा या देवी सर्वभूतेषु प्रतिकां श्री महाकाली चामुण्डा देवता महाहुतिं समर्पयामि स्वाहा ऐं महाकाल्यै स्वाहा ह्रीं महालक्ष्म्यै स्वाहा क्लीं महासरस्वत्यै स्वाहा ॐ ध्यायेयं रत्नपीठे शुककलपथितां शृण्वतीं श्यामलाङ्गीं न्यस्ते काङ्ग्रीं सरोजे शशिशकलधरां वल्लकीं वादयन्तीं ऋषिरुवाच स्वाहा ॐ अग्नप्तास्ते ततो दैत्यास्तण्डमण्डपुरोगमाः चतुरङ्गबलोपेता यजुरुभ्युज्युतायुधाः स्वाहा ददृशुश्चेततो देवीमीषद्दासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने स्वाहा ते दृष्ट्वा तां समादातो मध्यमं चक्रुद्युद्युताः आकृष्टा चापासिधरा तथा न्येतत्समीपगाः स्वाहा पञ्चकारुच्चैरम्बिका दानरीं प्रति कोपेन चास्या वदन्मषीवर्णामभूत्तदा स्वाहा प्रकोटिकुटिलात्तस्या ललाटफलकाद्रुतं कालीकरालवदना विनिष्कान्तासि पाशिनी स्वाहा भीषणं स्वाहा पुनश्च वज्रपातेन सुभवश्च समरे चैनं चक्रेणाभिजगानः क्तयाताडयामास ऐन्द्रितवसुरेश्वरं स्वाहा वैष्णवे चक्रविघ्नश्च रुधिरस्रां सम्भवैः प्रमाणे महासुरैः स्वाहा कौमारी वाराही च तदासिना माहेश्वरी शूलेन रक्तबीजं स्वाहा विषण्णां सुरां दृष्ट्वा चण्डिकाप्राः सत्वरा उवाच कालं चामुण्डे विस्तीर्णं वदनं गुरो स्वाहा चरणे तदुत्पन्नां महासुरान् एवमेष क्षयं दैत्यक्षीणरक्तो गमिष्यति स्वाहा भारवस्तु सत्याः सद्विदमानश्च कामाः ओम नमो देव्यै महादेव्यै शिवायै सदं नमः नमः प्रक्षुत्यै वज्रायै नियतः प्रहदास्पदां धान्गां धापरिवारं सायुधां धनसिदां प्रति महाकाले चामुण्डदेवां समर्पयामि स्वाहा ह्रीं महालक्ष्म्यै स्वाहा क्लीं महासरस्वत्यै स्वाहा अभिमूलस्येतास्ते पञ्चदशः सवितासि सत्यप्रदहो वरुणोऽसि योगा इन्द्रोऽसि कृतौदारुद्रोऽसि सुदेवः बहुकालश्रेयस्वरेन्द्रस्य प्रयोजिते गमेन्द्रो Iya, kanan di sini. Yang ini langsung. Devarehi kodamam tenjajanti Upayamagrehi toshyasvibhyanta sarasvatyetvendrayana sutrante Juvakku surama pashukikana mujavasure saja Nipipana subhasmarim intrang karmasavatam Uttramila vidalahas pashukino devendravadu Abhyesakku sarasvajivihi sarasvat
विद्वा भगवन्तम् स्वाहा ओम विचित्रमिदमाख्यातं भगवन् भवदाम महादिव्यश्चरितमाहात्म्यं रक्तबीजवदाश्रितं स्वाहा शम्भो यच्चेच्छाम्यहं श्रोतुं मृत्युबीजे निपातिते चकार शम्भो यत्कर्म निशुम्भश्चातिकोपनः स्वाहा ओम ऋषिरुवाच स्वाहा ओम चकारकोपमधुरं रक्तबीजे निपातिते शुम्भासुरो निशुम्भश्च हदस्मन्येतु चाहवे स्वाहा ॐ हन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यदावन् निशुम्भोत मुख्यया सुरसेनया स्वाहा तस्याकृतस्तथा पृष्ठे पार्श्वयोश्च महासुराः सन्दस्तस्तपुता क्रुद्धा हन्तुं देवीमुपाययोः स्वाहा आजगाम महावीर्य शुम्भो विश्वबलैर्वृतः निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मातृभिः स्वाहा ततो युद्धमतीवासीत् दिव्या सम्परिसम्पयोः सह वर्षमतीवोग्रं मेघयोरिव वर्षतोः स्वाहा चिच्छेदास्तान् शरांस्ताभ्यां चण्डिका स्वशरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ स्वाहा निशम्भो निशतं खड्गं चर्मचादाय सुप्रभम् अतादन्मूर्तिं सिंहं दिव्यवाहनमुत्तमं स्वाहा ताडिदेवाहने देवी क्षुरप्रेणासिमुत्तमं निशुम्भस्यासु चिच्छेद चर्म चाप्यष्टचन्द्रकं स्वाहा छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेपसोऽसुरः तामप्यस्य द्विधा चक्रे चक्रेणाभिमुखागतां स्वाहा कोपाद्मातो निशुम्भोत शूलं जिग्राहदानवः आयातं मुष्टिपा भूतेषु चेतनित्यविधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इंद्रियाणामधिष्ठा त्रिभूतानां चाखिलेषु या भूतेषु तस्यै शक्तिः સરસ્વતીનું સ્મરણ કરી ગણપત લાગુ પાર દયા કરો મા અંબિકા ગુણ તમારા ગવાર અંબારજ છેટલી તેજો ભક્તિ ભાવ કૃપા કરો કરુણામયી લેવાનું કમલા જગ જનની હે જગદંબા તું માને હું બાર જન્મ દીધો છે જગમહી તું થાજે રખવાર તારા ચરણે આવીને જોડો છું બે હાથ શીશ નમાવી વીરનવું બનજે અનાથની નાથ જય જય અંબે મા જય જય અંબે મા હે શક્તિ મા ભગવતી સાંભળ મારી વાત ગાવા છે ગુણ તારા મારે દિવસ ને રાત સચરાચર વ્યાપી રહી જળ સ્થળમાં છે વાસ સ્થાવર જંગમ તું વસે તુજ દર્શનની આશ શ્રદ્ધા રાખી રટ્યા કરું તારો પાવન નામ મુજને ભાલો લાગતું અંબા તારું ધામ આ કઠણ કળિકાળમાં જે કોઈ કરશે જાપ તેના ઉપર કાયમ રહે મા અંબાનો પ્રતાપ જય જય અંબે
विध विध रूप धरी बिरदाड़ी मैया करे सौनी रखवाड़ी माना चरण माजे कोई रहता अम्बा अम्बा जे कोई कहता दया दृष्टि माता नी पामी करी जाय माता ना नामे दुख ना दिवसो आवे जारे जे कोई अम्बे माने संभारे अम्बे मैया वारे आवे संकट थी भक्तों ने छोड़ावे सकल विश्व मां व्यापी रही छे एज अहीनी एज तही छे एना बिना कोई स्थल नहीं खाली ज्યાં જુઓ ત્યાં અંબા દયાળી દેવોને દુઃખ પડતા ચારે શક્તિને આરાધે ત્યારે રૌદ્ર રૂપ ધરી દૈત્ય સંહારે દેવી દયાળી સૌને ઉગારે મંગલમય માં મંગલ કરતી सकल जीवोना उदरन भरती पोषण करने प्रसन्न थाती ये पण गीत आनंद न गाती पाप न पंथे जे कोई जाता एनी शिक्षा करती माता पुण्य करे तो प्रसन्न रहती मन वांछित फल ने देती हे ते प्रेमी भजन करूं छु अमृत वाणी चरण धरूं छु सेवक ने शरणों मां लेजो भवानी कायम भेरे रेजो आ दुनिया मां कोई नथी तुझ बिन मारू मां बालक ने तू बचावजे प्रेमी पुकारू मां मन मारू मुंझा तू जारे अंबा याद करूं छु त्यारे शांति दाता माता मारी शांति पामू तुझने संभारी कलयुग આવ્યો રંગે રૂડો કામણ ગારો છે બહુ કૂડો એમાં તારી ભક્તિ માંગુ હાથ જોડીને પાએ લાગુ આરાસુરમાં અંબા બિરાજે દશે દિશામાં મહિમા ગાજે લાલ ધજા માની લહેરાતી दूर दूर थी ये देखाती पूनम भक्तो आवे चुंदड़ी ने नाळिયેર चढ़ावे दर्शन करता हैया हर के माने निरखी मुखड़ा मल के अरमानो अंतर मां लईने कहता भक्तो माने जईने शक्ति सौनी सांभळे वातो एथी मानो महिमा गवातो अंध होय ते पामे दृष्टि देवी कृपाथी जोवे सृष्टि आंगणो पण पर्वत चढ़ी जातो मूंगो मानो महिमा गातो आंटी खूंटी होय गमे ते जगदंबा ने कहता जेते मानी कृपाथी मार्ग मळतो श्रद्धानो जा દીવડો जलतो रोता आवे हसता जाता माना गुणला प्रेमे गाता लीला मानी जगमा न्यारी मैया सौनी प्यारी प्यारी डूंगर ऊपर वसती देवी वातेनी शू मारे कहवी वेद पुराणो महिमा वखाणी योगेश्वर कोई एने जाने मैया अल्पमती छे मारी महिमा तारो जगमा भारी गुण लगावा शक्ति देजे सरस्वती थई जीभे रेजे अंबा अमृत वाणी तारी भक्तोनु कल्याण करनारी सांभळता हૈયું हर खातू पापी जीवन पावन थातू जगदंबा तू जागती ज्योत जगतनी मां तारी दयाथी दुनियाना अंधारा दूर थाय गब्बरगढ़ अंबानो शोभे जोवा मारू मनडું લોભે જાત્રા કરવા જારે જાતો હૈયામાં આનંદ ઉભરાતો ગબ્બર ઉપર માની દેરી
જોગીને જવલા આપે પછેડી માલે ગોવાળ જાતો મનમાં એ તો ખૂબ મુંજાતો ગોવાળ મનમાં આક્રોશ રાખે જવલા જંગલમાં ઢોળી નાખે દુઃખની સાથે ઘેરે જાતો ગાય ચરીને એ પસ્તાતો ઘેર જઈને પછેડી જોતા બેચાર જવલા ચોટી રહ્યા હતા એ જવલા સોનાના હાડ્યા સંશય મનના માએ ટાળ્યા ગોવાળ મનમાં ઘણું પસ્તાયો જવલા નાખ્યા તા ત્યાં આવ્યો પણ ત્યાં એણે કાંઈ ન ભાળ્યું મનડું એણે ઘણું એ બાળ્યું અંબાને ના ઓળખી શક્યો મૂરખ મનથી ઘણું એ બક્યો જગદંબાની એવી માયા જોવા ના મળી જરીએ છાયા આવું જાણી ચેતો જીવો અંતરમાં પ્રગટાવો દીવો અનેક સ્વરૂપે અંબા આવે તો વિધિપૂર્વક તારો ઉપચાર અર્પણ કરીએ આપણે ભગવાનને. તારું નામ બી વિધિ છે, નામ બી તારું સાર્થક થાય એ પ્રમાણે ભાઈ દિવ્યેશભાઈ તમે ને બેન ઊભા થઈને એની પાસે સંકલ્પ કરાવડાવો. દીકરા ઊભી રહી છે 2 મિનિટ. એને પાણી હાથમાં આપી દો. ઓમ અદ્ય પૂર્વોચ્ચારિત દેવંગ્રહ ગુણ વિશેષેણ વિશિષ્ટાયામ શુભ પુણ્યતિથૌ ત્રિદિન સાધ્ય શતચંડીયાગાખ્ય કર્માંગી ભૂતમ ભગવતી શ્રી મહાકાલી મહાલક્ષ્મી મહાસરસ્વતી ત્રિગુણાત્મિકા રાજરાજેશ્વરી કૃપા વાંછના ફલ પ્રાપ્ત્યર્થમ યથાશક્તિ તો ભક્તિશ્ચ નૃત્ય આરાધના પૂર્વકમ નૃત્યોપચારાન અર્પણમ કરીશ્યે. મૂકી દીધી દીકરા પાણી અર્પણ કરે છે. આપણે સંકલ્પ કર્યો છે કે આ ઉપચાર માતાજીને અર્પણ થાય છે એટલે અહીંયાથી એ નૃત્ય કરતાં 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 યજ્ઞશાળામાં જશે, માતાજીની સમક્ષ પણ નૃત્ય અર્પણ કરશે. પછી પૂર્ણ ત્યાં જ કરજો અંદર, હા, પછી બહાર નહીં આવતા ચાલુમાં. પણ જ્યારે યજ્ઞશાળામાં બેન જાય ત્યારે કોઈએ પણ યજ્ઞશાળામાં ધસારો કરીને પહોંચી નથી જવાનું. આપણને વિડીયો ઉતારતા જ છે ભાઈ, આપણને જોવા મળશે એટલે બધા અહીંયા જ બેસી રહેજો અને શાંતિથી નિહાળજો. બોલો શ્રી અંબે માત કી. મધુરમ
માતાજીની શક્તિનું આ એક પ્રદર્શન ગઈકાલે ચિરાગ મહારાજ શ્રીએ આપણને